हरिः ओम् नमः सर्वेभ्यः। भाषापाकः तृतीयः इत्यस्य अद्य अष्टमः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सुबन्तचिन्तनम् इति प्रथमं प्रकरणम् अधीयमानम् अस्ति। तत्र अग्रे 31-द्विशततमात् पाठात् प्रारम्भं कुर्मः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 31-द्विशततमः पाठः प्रतीहार इति शब्दस्य भिन्नान् अर्थान् विवृणोति। तत्र प्रतीहार इति शब्दः प्रामुख्येन त्रिषु अर्थेषु कोशेषु प्रयुक्तः दृश्यते। प्रतिहरणं to strike back, to reject, to oppose, to defend इति आशयः। द्वारं डोर् इति द्वितीयः अर्थः। नो चेत् द्वारपालः द्वाररक्षकः द डोर् कीपर् इति तृतीयः अर्थः। कोशेषु एते सर्वेपि अर्थाः श्लोकरूपेण दत्ताः सन्ति। द्वारं प्रतीहारः इति अमरकोशे द्वारम् इत्यस्य पर्यायरूपेण प्रतीहारः इति शब्दः पाठ्यते। प्रतीहारो द्वारपालः इति तत्रैव अग्रे उक्तमस्ति। द्वारी द्वास्थे प्रतीहारः इति अग्रे तादृशः निर्देशः लभ्यते। अनेन प्रकारेण त्रिषु अर्थेषु अयं शब्दः प्रयुज्यते। अस्य शब्दस्य सिद्धिः कथम् इति चेत् सर्वत्रापि घञ् इति प्रत्ययः विधीयते। सूत्रं तु भिन्नमस्ति। प्रतिहरणम् इत्यत्र भावः प्रदर्श्यते, अतः अत्र भावे इति सूत्रेण भावे घञ् प्रत्ययः भवति। प्रतिहरणम् इत्युक्ते प्रतीहारः। द्वारम् इत्यस्मिन् अर्थे अधिकरणे घञ् प्रत्ययः भवति। सो प्रतिह्रीयते अत्र the place where something gets rejected or something gets defended. So essentially the door of the house from where the entities stop coming in, you can close the door and block the passage for the entities. अतः प्रतिह्रीयते आव्रियते इत्युक्ते closed, आवरणं क्रियते अत्र, that place is the door, प्रतीहारः. So प्रतिह्रीयते आव्रियते अत्र इति प्रतीहारः अनेन प्रकारेण अकर्तरिचकारके संज्ञायाम् इति सूत्रेण अधिकरणे घञ् प्रत्ययः भवति। इदानीं प्रक्रियां पश्यामः। प्रक्रिया सरला एव अस्ति। प्रति उपसर्गपूर्वका रु इति धातुः, घञ् इति प्रत्ययः, अचोणिति इति वृद्ध्यादेशे कृते रु इत्यस्य हार इति भवति। तत्र प्रति प्लस हार इति स्थिते प्रति इत्यस्य इकारस्य कथञ्चित् दीर्घादेशः भवति। तत्र सूत्रमस्ति उपसर्गस्य घञ् अमनुष्ये बहुलम्। कः अर्थः? यत्र घञ् प्रत्ययान्तः शब्दः उपसर्गस्य उपस्थितौ प्रयुज्यते, तत्र यदि मनुष्यस्य निर्देशः नास्ति तर्हि उपसर्गस्य अन्तिमवर्णस्य दीर्घादेशः भवितुम् अर्हति। अतएव अत्र प्रति प्लस हार इत्यत्र प्रति इत्यस्य इकारस्य दीर्घादेशे कृते प्रतीहार इति शब्दः सिद्ध्यति। दीर्घादेशः सर्वदा भवति इति न, उपसर्गस्य घञ् अमनुष्ये बहुलम् इति सूत्रमस्ति। इदानीं पश्यामः। प्रतीहारः इति शब्दस्य त्रयः अर्थाः अस्माभिः दृष्टाः। तत्र प्रतिहरणम् is अमनुष्य, the bhava is different than the manusya. द्वारम् इति अपि मनुष्यः नास्ति, अतः एतयोः द्वयोः शब्दयोः विषये अवश्यम् अनेन सूत्रेण दीर्घः भवितुम् अर्हति। परन्तु द्वारपालः इति तु मनुष्यः, the door keeper is a person. अतः अत्र
सूत्रे अमनुष्ये इति निर्देश सामर्थ्यात् द्वारपालः इति अर्थः इष्यते चेत् प्रतीहार इति शब्दः नैव सिद्ध्यति। तर्हि द्वारपालः अस्मिन् अर्थे प्रयुज्यमाणः प्रतीहारः इति दीर्घघटितः शब्दः कथं सिद्ध्यति इति अत्र प्रश्नः। अस्य भिन्नेषु व्याख्यानेषु भिन्नानि समाधानानि दत्तानि सन्ति। तत्र त्रीणि भिन्नानि समाधानानि पश्यामः। सर्वप्रथमं तु बालमनोरमायां तत्रैव उपसर्गस्य घयमनुष्ये बहुलं तत्रैव किमुच्यते, दौवारिके प्रतीहारशब्दे दीर्घः तु अप्रामाणिकः। So the word pratihara cannot be used to indicate dwarapala when you are having a dirghadesha over there. For the dwarapala, you should use pratihara with the rasvadesha. For other two meanings, you can use the dirghadesha. So dauvarike ityukte dwarapalaha ityasmin arthe प्रतिहारः इति शब्दः यत्र दीर्घः दृश्यते सः अप्रामाणिकः, पंडितैः नानुमन्यते, अनुचितः, असाधु अस्ति इति आशयः। नो चेत् यदि तत्र दीर्घघटितस्य अपि शब्दस्य कथञ्चित् साधुत्वं वक्तव्यं तर्हि यद्वा प्रतीहारः द्वारं तस्थद्वा मनुष्ये गौणः इति स्पष्टीकरणं दीयते। कः अर्थः? प्रतिहार विद दीर्घ फॉर्म एक्चुअली मीन्स द्वारम, परंतु तत्र द्वारे यः मनुष्यः तिष्ठति तस्य निर्देशः अपि गौणत्वात् प्रतिहार इत्यनेनैव क्रियते। अतः मूलः अर्थः तु प्रतिहारः इत्यस्य द्वारम् इति अस्ति गौणत्वात्। So very simple example, when you want to call a cab driver or a rickshaw driver who is driving the rickshaw or a cab, you will say a cab or hey rickshaw. So when you call the cab, a cab is an inanimate object that's not going to talk to you. You are essentially referring to the cab driver. Or when you say hey rickshaw, you are talking to the rickshaw driver. अतः अत्र तस्थद्वात् इत्युक्ते तत्र कैब मध्ये नो चेत् रिक्षायां यः कोऽपि स्थितः अस्ति तस्य निर्देशार्थम् अपि सः एव शब्दः प्रयुज्यते। अनेनैव प्रकारेण प्रतिहारः इत्यस्य मूलः अर्थः द्वारं, परन्तु तस्थद्वात् तत्र मनुष्ये अपि अस्य शब्दस्य प्रयोगः दृश्यते इति बालमनोरमायां स्पष्टीकृतमस्ति। अस्मिन्नेव सन्दर्भे अयमेव विषयः तत्त्वबोधिन्याम् अपि स्पष्टीकृतः दृश्यते। कथं तर्हि दौवारिके प्रतीहार शब्दप्रयोगः इति चेत् अत्र आहुः प्रतिहारः द्वारं तास्थ्यात् ताच्छब्द्यम् इति। सो द एंटिटी इज प्राइमरीली रेफरिंग टू द डोर, परंतु तत्र यः तिष्ठति गौणत्वात् तस्यापि प्रतिहारः इत्येव निर्देशः। अनेन प्रकारेण प्रतिहारः इत्यत्र द्वारपालस्य निर्देशार्थम् अपि दीर्घः भवितुम् अर्हति। अमरकोशस्य सुधाव्याख्याने द्वितीयं किञ्चित् स्पष्टीकरणं लभ्यते। तत्र किमुक्तमस्ति? What he says is, take the word pratihara indicating the act of stopping, भावे घय प्रत्यय कृते प्रतिहारः इति यः शब्दः सिद्ध्यति प्रतिहरणम् इति तस्य अर्थः। So take that word pratiharah, which would indicate the bhava, and add an acha tadhita pratyaya on the top of it. So pratiharah asya asti. Pratiharah, the act of stopping, iti asya karyam asti. So what is the purpose or what is the role of a doorkeeper? To stop incoming entries. Ataha pratiharah ityukte janavaranam, to stop people from entering, to defend them. एतादृशम् अस्य कार्यम् अस्ति. सो तद् अस्य अस्ति इत्यस्मिन् अर्थे तद्धित प्रकरणे अर्ष आदिभ्यः अच इति सूत्रेण अच इति कश्चन प्रत्ययः पाठ्यते. यूज दैट प्रत्यय ओवर हियर. अतः प्रतिहार मीन्स द एक्ट ऑफ स्टॉपिंग,
प्लस अच गिव्स प्रतीहार, इदानीं तस्य कः अर्थः? जनवारणम् अस्य अस्ति, अस्य कार्यम् अस्ति, अस्य अधिकारः अस्ति, सः प्रतीहारः इत्युक्ते द्वारपालः। अतः प्रतीहारः जनवारणम् अस्य अस्ति, सः अर्ष आदिभ्यः अच इति सूत्रेण अच् प्रत्यये कृते द्वारपालः इत्यस्मिन् अर्थे प्रतीहारः इति शब्दः सिद्ध्यति इति द्वितीयं स्पष्टीकरणम्। तृतीयं स्पष्टीकरणं दुर्घटवृत्तौ दृश्यते। वेरी सिली टू बी ऑनेस्ट, परन्तु तत्र लिखितमस्ति। तत्र उपसर्गस्य घय्य मनुष्ये बहुलम् इत्यस्मिन् सूत्रे सः एव प्रश्नः क्रियते, परिवारः और प्रतिहारः एतेषु सर्वेषु स्थलेषु दीर्घादेशः कथम् इति चेत् बहुलवचनात् मनुष्येऽपि क्वचित्। सः किं वदति? द सूत्रम हैज द वर्ड बहुलम। व्हाट इज बहुलम? बहुलम इत्युक्ते नियमस्य अभावः। क्वचित् भवति क्वचित् न भवति, तादृशं कार्यं बहुलम इति नाम्ना निर्दिश्यते। अतः उपसर्गस्य घै अमनुष्ये बहुलम इत्युक्ते अमनुष्ये कुत्रचित् भवति, मनुष्ये अपि कुत्रचित् भवति। So the word bahulam itself gives all the guarantee or all the free way for doing all these kind of transformations. अतः बहुलवचनात् मनुष्येऽपि क्वचित् अनेन प्रकारेण कथञ्चित् सिद्धिः भवति। नो चेत् तत्र अन्येषामपि दृश्यते इति सूत्रमस्ति। So there is a back door given by Panini himself, अन्येषामपि दृश्यते. This particular sutram says that in some cases a dirghadesha can be seen when there is no other sutram. So अन्येषामपि दृश्यते इति सूत्रेण दीर्घादेशः सम्भवति। अनेन प्रकारेण अत्र त्रिषु अपि व्याख्यानेषु प्रतीहारः इत्यत्र द्वारपालः इत्यस्मिन् अर्थे कथं दीर्घः भवति, तस्य त्रीणि भिन्नानि समाधानानि दत्तानि सन्ति। द्वारद्वारस्थयोः अभेदः, नॉट भेदः, द्वारद्वारस्थयोः अभेदः इति बालमनोरमायां तत्त्वबोधिन्याम् उच्यते। प्रत्यहरणक्रियां करोति इत्यस्मिन् अर्थे अच् प्रत्ययेन सिद्धिः इति सुधाव्याख्याने उच्यते। नो चेत् बहुलग्रहणसामर्थ्यात् मनुष्येऽपि क्वचित् दीर्घः, अन्येषामपि दृश्यते इति दीर्घः, अनेन प्रकारेण दुर्घटवृत्तौ समाधानं दत्तम् अस्ति इति त्रिभिः प्रकारैः द्वारपालः अस्मिन् अर्थे प्रतीहारः इति शब्दः साधयितुं शक्यः। अत्रैव भवतां पुस्तके विद्यमानः 31+200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 32+200तमः पाठः अश्वत्थामा इति शब्दस्य व्युत्पत्तिं स्पष्टीकरोति। तत्र सर्वैः अपि ज्ञायते कः अश्वत्थामा इति चेत् द्रोणपुत्रः अश्वत्थामा। तत्र अश्वत्थामन् इति नकारान्तं प्रातिपदिकम् अस्ति। अस्य शब्दस्य व्युत्पत्तिः सिद्धिः कथं भवति इति चेत् अश्वस्य स्थाम इव स्थामयस्य। स्थाम इत्युक्ते बलम्, somebody whose strength is as good as that of a horse. अश्वस्य इव स्थामयस्य, अनेन प्रकारेण बहुव्रीहि समासे कृते अयं शब्दः सिद्ध्यति। अश्वस्य यादृशं स्थाम, स्थाम इत्युक्ते बलं, नकारान्तः नपुंसकलिङ्गशब्दः अस्ति। स्थाम, स्थाम्नि, स्थामानि। सो स्थामन् इत्युक्ते बलं, अश्वस्य यादृशं स्थाम तादृशम् एव स्थाम यस्य बालकस्य, सः अश्वत्थामा इति आशयः। तत्र महाभारते अपि अनेनैव प्रकारेण अश्वत्थामा इति शब्दस्य व्युत्पत्तिः प्रदर्शिता दृश्यते।
स जातमात्रो व्यनदत् यथेवोच्चैः श्रवाः हयः तच्छ्रुत्वान्तर्हितं भूतम् अंतरिक्षस्थम् अब्रवीत्. So when the balaka was born, he made a large sound just like a horse. So ashvasya iva asya yat sthamanadatav pradisho gatam ashwathama eva baloyam tasman namna bhavishyati. And therefore he was given the name as Ashwathama. तत्र रूपं कथं सिद्ध्यति इति चेत् अश्व इति पूर्वपदं, स्थामन् इति उत्तरपदं, तत्र पृषोदरादीनि यथोपदिष्टम् इति सूत्रेण सकारस्य तकारादेशः भवति. So पृषोदरादीनि यथोपदिष्टं, we will soon learn this sutram in the next class. पृषोदरादीनि यथोपदिष्टं is like a back door. यत्र अन्यैः सूत्रैः कथञ्चित् शब्दस्य साधुत्वं प्रतिपादयितुं न शक्यते, तत्र एते शब्दाः यथोपदिष्टं यथाशिष्टैः उपदिष्टाः सन्ति तथा तेषां साधुत्वं स्वीकर्तव्यम् इति अत्र पृषोदरादीनि यथोपदिष्टम् इति सूत्रेण अनुमन्यते. अतः अश्व प्लस स्थामन् इत्यत्र सकारस्य तकारादेशः कथं सञ्जातः इति चेत् तत्र सूत्रं नास्ति. अतः पृषोदरादीनि यथोपदिष्टम् इति सूत्रस्य सामर्थ्यादेव अश्व प्लस सकारस्य तकारादेशे कृते थामन् एकत्रीकरणं कृत्वा अश्वत्थामन् इति शब्दः सिद्ध्यति. इदानीम् अश्वत्थाम अकारान्तः पुल्लिङ्गः शब्दः अश्वत्थाम इति शब्दः अपि संस्कृतभाषायां विद्यते, परन्तु सः शब्दः अश्वत्थामा इत्यस्य कृते नास्ति, अपितु अश्वत्थामा इत्यस्य अपत्यम्, अश्वत्थामा इत्यस्य पुत्रः इत्यस्मिन् अर्थे, नो चेत् अश्वत्थामा इत्यस्मात् सञ्जातः, he was born from अश्वत्थामा इत्यस्मिन् अर्थे भिन्नस्य प्रत्ययस्य योजनेन सिद्ध्यति. So अश्वत्थाम्नः जातः, generally the meaning is apatyam, but technically it is not the apatya pratyaya, it is the jatah. Tatra jatah iti pratyayah asti. So अश्वत्थाम्नः जातः, अश्वत्थाम्नि जातः इति प्रायेण भवेत्. तत्र जातः इति सप्तम्यन्तं सामर्थ्यम्. अश्वत्थाम्नि जातः इत्यस्मिन् अर्थे अश्वत्थामन् इति शब्दात् दित्यदित्यादित्यपत्युत्तरपदात् इति सूत्रे स्थाम्नः अकारः इति किञ्चित् वार्तिकं पाठ्यते. अनेन वार्तिकेन अ इति प्रत्ययः दीयते. अयम् अ इति प्रत्ययः अश्वत्थामन् इत्यनेन सह प्रयुज्यते. अतः अश्वत्थाम्नि जातः इत्यस्मिन् अर्थे अश्वत्थामन् इति शब्दात् अ इति प्रत्यये कृते अश्वत्थामन् प्लस अ न स्थिद्धिते इति टुलोपे कृते अश्वत्थाम इति शब्दः सिद्ध्यति. अतः अश्वत्थाम इति अकारान्तः शब्दः द्रोणपुत्रः इत्यस्य अर्थेन प्रयोक्तव्यः, अपि द्रोणपुत्रात् सञ्जातः, द्रोणपुत्रे जातः इत्युक्ते तस्य अपत्यम् इत्यस्मिन् अर्थे अश्वत्थाम इति अकारान्तः शब्दः प्रयोक्तव्यः. किञ्च तस्य पुत्रस्य निर्देशार्थं, वॉट एवर वाज बोर्न फ्रॉम अश्वत्थामन्, तस्य पुत्रस्य निर्देशार्थं अश्वत्थाम इति शब्दः यथा प्रयुज्यते तथैव अश्वत्थामन् इति शब्दः अपि प्रयुज्यते. So the one who is born out of Ashwathaman can still be called Ashwathaman. There is a pratyaya vidhanam over there. So in the same sutram ditya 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 patyuttara padatanyah, the same pratyaya a, when it gets added in the meaning of Ashwathamni bhavaha, slight difference between jataha and bhavaha, essentially it's all same when it comes to practical applications, परंतु अश्वत्थाम्नि भवः इत्यस्मिन् अर्थे सेम प्रत्यय अ इति प्रत्यये कृते तत्र अन्यदेकं वार्तिकं पाठ्यते. भवार्थे तु लुग् वक्तव्यः. कः अर्थः? अयम् अ प्रत्ययः
यैः तद्धितप्रकरणस्य किञ्चित् अध्ययनं कृतं तेषां कृते अयं शैक्षिकेषु सर्वेषु अपि अर्थेषु अत्र पाठितः अस्ति। अतः शेषाधिकारे पाठिताः ये केऽपि भिन्नाः अर्थाः, some 20 odd meanings are there, एतेषु सर्वेषु अपि अ इति प्रत्ययः भवति। तत्र भवः इत्यस्मिन् अर्थे अस्य अ प्रत्ययस्य लुक् भवति। इत्युक्ते अश्वत्थामन् प्लस अ, दिस अ गोes away, nothing remains, अतः अश्वत्थामन् इत्येव अवशिष्यते। अतः भवार्थे लुग् वक्तव्यः इति वार्तिकेन तस्य लुकि कृते अश्वत्थामन् इत्येव सिद्ध्यति। अश्वत्थाम्नि भवः, सः अपि अश्वत्थामा इति प्रथमा एकवचनं, प्रातिपदिकं तु अश्वत्थामन् इति। अनेन प्रकारेण अश्वत्थामा इति शब्दः द्रोणस्य पुत्रस्य निर्देशार्थम्, अपि च अश्वत्थाम्नः अपि पुत्रस्य निर्देशार्थम् अश्वत्थाम इति अकारान्तपुल्लिङ्गः शब्दः, नो चेत् अश्वत्थामन् इति नकारान्तः पुल्लिङ्गः शब्दः इति द्वयोः शब्दयोः साधुत्वम् अत्र पाठितम् अस्ति। अत्रैव भवतां पुस्तके विद्यमानः 32अधिक-200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 33अधिक-200तमः पाठः कौरव्य तथा च पाण्ड्य इति शब्दयोः अर्थम् एतयोः शब्दयोः केषाञ्चन रूपाणां विषये किञ्चित् प्रतिपादयति। तत्र कौरव्य इति शब्दस्य विषये आदौ पश्यामः। कुरु इति शब्दात् तस्य अपत्यम् इत्यस्मिन् अर्थे कुरुनादिभ्योऽण्यः इति सूत्रेण ण्य इति प्रत्ययः विधीयते। अत्र मया प्रदर्शितमस्ति कुरुनादिभ्योऽण्यः इति सूत्रं। कुरु इति क्षत्रियवाची शब्दः जनपदस्य नामरूपेण अपि प्रयुज्यते। So Kuru word is overloaded. It can refer to the kingdom and it can refer to the family. अनेन प्रकारेण यत्र एकः एव शब्दः मनुष्यस्य कृते तथा च जनपदस्य कृते उभयथा प्रयुज्यते, तत्र तस्मात् शब्दात् तस्य अपत्यम् इत्यस्मिन् अर्थे विशिष्टरूपेण प्रत्ययाः उक्ताः सन्ति। तेषु कुरु इति शब्दात् ण्य इति प्रत्ययः उच्यते। अतः कुरु प्लस ण्य इत्यत्र प्रक्रियां कृत्वा कौरव्य इति भवति। कौरव is different, that's अण प्रत्यय, we are not talking about that. कौरव्य इति ण्य प्रत्यये कृते रूपं सिद्ध्यति। किं नाम कौरव्य इति? कौरवाः इत्येव, परन्तु कौरव्य इति तत्र शब्दः। अनेनैव प्रकारेण पाण्डु इति शब्दात् तस्य अपत्यम् इत्यस्मिन् अर्थे पाण्डोः ड्यण इति वार्तिकेन ड्यण इति प्रत्यये कृते पाण्ड्य इति शब्दः सिद्ध्यति। सेम् थिङ्ग्, परन्तु अत्र केवलं वार्तिकमस्ति। पाण्ड्योः ड्यण इति वार्तिकमस्ति। अनेन वार्तिकेन पाण्डु शब्दः मनुष्यस्य अपि नाम जनपदस्य अपि नाम, अतः तत्र ड्यण इति प्रत्यये कृते पाण्ड्य इति शब्दः सिद्ध्यति। पाण्डु प्लस ड्यण पाण्ड्य इति भवति। इदानीम् अत्र कुरुनादिभ्योऽण्यः इत्येव अग्रे किञ्चित् पश्यामश्चेत्, so basically this entire section starting from 41168 41169 and so on, अत्र किमुक्तमस्ति? जनपद शब्दात् क्षत्रियात्, a word which also indicates the kshatriya and also indicates the name of the janapada, overloaded word. तादृशात् शब्दात् भिन्नाः प्रत्ययाः अत्र अस्मिन् प्रकरणे पाठिताः वर्तन्ते। जनपद शब्दः यः क्षत्रियवाचकः अपि अस्ति, तस्मात् शब्दात्
अत्र ऐ इति अस्ति, अत्र अण् इति अस्ति, यङ् इति अस्ति, ण्य इति अस्ति, भिन्नाः प्रत्ययाः पाठिताः सन्ति। एतेषां प्रत्ययानां विधानं कृत्वा अग्रे 41174 इत्यत्र किमुच्यते? ते तद्राजाः इत्युक्ते क्षत्रियवाचिनी जनपदनामानि तेभ्यः तस्य अपत्यम् इत्यस्मिन् अर्थे ये केऽपि पञ्च-षट् प्रत्ययाः अस्माभिः इदानीं दृष्टाः ते सर्वे तद्राज इति संज्ञकाः भवन्ति. This is a technical grammatical term. What is a tadraja? It is a set of some 5-6 pratyayas which are explicitly given to the words which are overloaded. What kind of overloading? Janapadasya nama and kshatriyasya nama. जनपदानां कानि उदाहरणानि? इक्ष्वाकुः इति अस्ति, पञ्चाल इति अस्ति, कुरु इति अस्ति, पाण्डु इति अस्ति. So these are the words that are overloaded. They can represent the janapada as well as the kshatriya. एतेभ्यः शब्देभ्यः ये प्रत्ययाः विधीयन्ते. The words are not being called tadraja. एतेभ्यः शब्देभ्यः ये प्रत्ययाः विधीयन्ते तेषां तद्राज इति संज्ञा दीयते. Why is this term important? तद्राज इति संज्ञायाः किं प्रयोजनम् इति चेत् तद्राज प्रत्ययः यस्मात् शब्दात् विधीयते तस्य शब्दस्य, so like for example kuru plus ण्य becomes कौरव्य. So कौरव्य इति तद्राज प्रत्ययान्त शब्दः अस्ति. अस्य शब्दस्य बहुवचने यदा प्रयोगः भवति, नॉर्मल सुबन्त बहुप्रथमा द्वितीया तृतीया बहुवचनं, तत्र तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति सूत्रेण तद्राज प्रत्ययस्य लोपः जायते. Very peculiar case where a tadhita pratyaya that was originally added is removed when we want to talk about the bahuvachana forms alone. अतः बहुवचनस्य रूपं मूलशब्दसदृशं भवति. किमुदाहरणं? कौरव्य इति शब्दं स्वीकुर्मश्चेत् प्रथमा एकवचने कौरव्यः, प्रथमा द्विवचने कौरव्यौ, परन्तु प्रथमा बहुवचने कौरव्याः इति न भवति. As soon as that just pratyaya comes over there, तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति सूत्रेण ण्य प्रत्ययस्य लोपः भवति. अतः just gets added to कुरु. So कुरु शब्दस्य बहुवचनं किं? कुरवः. तदेव बहुवचनं कौरव्य शब्दस्य. कौरव्यः, कौरव्यौ, कुरवः इति भवति. Same thing for all vibhaktis. Kauravyam, Kauravyau, not Kauravyan, but Kuru shabdasya dvitiya bahuvachanam, Kurun. Kauravyena, Kauravyabhyam, Kurubhihi. Anena prakarena sarvatra bahuvachane pratyayasya lopaha bhavati. Now this might be something completely new to you all. So on the Shabda Patha, we have all such words already enumerated. So for example, Panchala is there, Yaska is there, Gargya, Maitreya, Kharapayana, Atreya, Bhargava. So let's see Bhargava for example. Bhargavaha, Bhargavau, Bhrugavaha, not Bhargavaha. Bhargavam, Bhargavau, Bhrugun. Anena prakarana, you have that entire list, some 15, 20, 25 words are there. All have been enumerated on the Shabda Patha. You should be able to go and see these words. The Bahuvachana form will be peculiar. That will be different than the normal expected Bahuvachana form. Moola Shabdat tatra jas, shas, bhis, ete sarve pratyayaha bhavanti. Ataha बहुवचने यदि प्रयोगः कर्तव्यः तर्हि कुरवः गच्छन्ति इति वक्तव्यम्. कौरव्याः गच्छन्ति इति न वक्तव्यम्. देयर इज नो वर्ड कॉल्ड कौरव्याः. कुरवः गच्छन्ति इति वक्तव्यम्. अनेनैव प्रकारेण पाण्ड्य शब्दस्य विषये अपि
पांड्यः, पांड्यौ, and then you have पांडवः. पांड्यम, पांड्यौ, and then you have पांडून्. पांड्येन, पांड्याभ्याम, and then you have पांडुभिः. You get the idea. अतः अत्रापि पांडवः गच्छन्ति. See the style. पांडवः, one might think it is एकवचनम, but पांडवः गच्छन्ति इति साधु अस्ति. पांड्याः गच्छन्ति इति साधु नास्ति. Obviously पांडवः गच्छति इति अपि साधु, तत्र भिन्नः प्रत्ययः. We are not talking about that. अत्र अस्मिन् सन्दर्भे पांडवः इति बहुवचनस्य रूपम्, अतः पांडवः गच्छन्ति इति साधु, पांड्याः गच्छन्ति इति असाधु. पांड्याः गच्छन्ति इति प्रयोगः न करणीयः, कौरव्याः गच्छन्ति इति प्रयोगः न करणीयः. But who is going to listen to me? Therefore वेणिसंहारे कौरव्याः पशवः इति प्रयोगः दृश्यते. रघुवंशे पांड्याः इति प्रयोगः दृश्यते. Let's go back. I just now told कौरव्याः इति असाधु, पांड्याः इति असाधु, परन्तु तत्र साहित्ये एतादृशाः प्रयोगाः दृश्यन्ते. वेणिसंहारे कौरव्याः पशवः किं भवेत्? कुरवः पशवः इति भवेत्. रघोः पांड्याः, अनेन प्रकारेण प्रयोगाः कृताः दृश्यन्ते. अतः अस्माभिः किं कर्तव्यं? स्थितस्य गतिः चिन्तनीया. I have mentioned this again and again throughout the course. So स्थितस्य गतिः चिन्तनीया इति नियमेन कथञ्चित् अत्र साधुत्वं वक्तव्यम्. तर्हि तत्र कथं साधुत्वम् उच्यते इति चेत्, they find out a separate pratyaya called yat, which is used in the meaning of tatra sadhuhu. What is tatra sadhu is appropriate over there. So kauravye sadhuhu, meaning does not change. Essentially it means the same thing, but somehow to satisfy the rules of the grammar we have to add some other pratyaya which is not tadraja samyaka. So if a pratyaya is not tadraja samyaka, तत्र बहुवचनं नियमित रूपेण कौरव्यः, कौरव्यौ, कौरव्याः इति भवति. अतः कौरव्य इति शब्दात् कौरव्ये साधु इत्यनेन कौरव्य प्लस यत्, नो चेत् पांड्य प्लस यत्, अनेन प्रकारेण कौरव्ये साधु, पांड्ये साधु इत्यस्मिन् अर्थे यत् इति प्रत्यये कृते सः एव शब्दः सिद्ध्यति. So essentially we add a dummy pratyaya with a harmless meaning, we get back the same word. Idanim saha tatra tadraja pratyayantah shabdah nasti. So tadraja pratyay is sitting somewhere in between, not at the end. So it is not a tadraja pratyayanta shabda. Atah tatra bahuvachane kleshah nasti, kauravyaha pandyaha iti kathanchit samarthaniyam. So this is not how the general usages should be done. This is केवलं स्थितस्य गतिः चिन्तनीया. अयमेव विषयः तत्र सिद्धान्तकौमुद्यां बालमनोरमायां च उक्तः अस्ति. सो तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति सूत्रमस्ति. अनेन सूत्रेण बहुवचने तद्राजप्रत्ययस्य लोपः उच्यते. बहुषु अर्थेषु तद्राजस्य लुक् स्यात्. तद्राजप्रत्यय is removed. He gives an example. पाञ्चालः, पाञ्चालौ, पञ्चालाः. अनेन प्रकारेण बहुवचनस्य कानिचन उदाहरणानि दत्तानि सन्ति. एतदुक्त्वा अग्रे प्रश्नः क्रियते, कथं तर्हि कौरव्याः पशवः इति वेणिसंहारे, रघोः पाण्ड्याः इति रघुवंशे. तर्हि तत्र कौरव्ये साधु, पाण्ड्ये साधु इति समाधेयम् इति स्पष्टीकर्तव्यम्. बालमनोरमायाम् अयमेव विषयः अग्रे स्पष्टीक्रियते. कौरव्याः इत्यत्र ण्य प्रत्ययः अस्ति, पाण्ड्य इत्यत्र ड्यण प्रत्ययः अस्ति. एतौ तद्राजसम्यक प्रत्ययौ. एतयोः बहुषु इत्युक्ते बहुवचनस्य विषये लुक् भवितुमर्हति. अतः अत्र तत्र साधु इति अर्थः स्वीक्रियते. कौरव्य शब्दात् पाण्ड्य शब्दात् तत्र साधु इति यत् प्रत्यये यस्येति च इति अकारलोपे यत् प्रत्ययस्य तद्राजत्व अभावात् लुक् न भवति इति आशयः. इति अत्र सिद्धान्तकौमुद्यां बालमनोरमायां च स्पष्टीकरणं दत्तमस्ति.
अस्मिन्नेव संदर्भे दुर्घटवृत्तौ अपि काचित् भिन्ना चर्चा कृता दृश्यते। तत्र कौरव्याः पशवः इति वेणीसंहारे निर्दिष्टः प्रयोगः अपि दर्शितः अस्ति। तत्र सः किं स्पष्टीकरोति इति चेत् अष्टाध्याय्यां यथा कुरुनादिभ्यः ण्यः इति सूत्रमस्ति तथैव किञ्चित् उपरि पूर्वं गच्छामः 151 इत्यत्र कुर्वादिभ्यो ण्यः इति अन्यत् सूत्रमस्ति. So this needs a little explanation. कुर्वादिभ्यो ण्यः इति सूत्रेण तस्य अपत्यम् इत्यस्मिन् अर्थे कुरु and others, these words get a ण्य pratyaya. So understand this. कुरु इति शब्दात् ण्य इति प्रत्ययः द्वाभ्यां सूत्राभ्यां दीयते. There is a sutram 41151 which just gives the ण्य pratyaya for the word kuru. There is no constraint like janapada, kshatriya or anything else. केवलं कुरु इति शब्दः अस्ति चेत् ण्य प्रत्ययः भवति. A little down the line we have कुरुनादिभ्यः ण्यः. अनेन सूत्रेण कुरु इति शब्दात् पुनः ण्य प्रत्ययः दीयते, परन्तु तत्र कुरु इति शब्दः क्षत्रियवाचकः प्लस जनपदवाचकः इति भवेत्. So you have to look in the context. If you are talking about the Kurus, which is basically the Kuru kingdom, you have to use Kurunadibhyo ण्यः. If you are talking about a general Kuru, not necessarily the one associated with the Mahabharata and so on, not the one which have their own kingdom and so on, then you revert back to the simple pratyaya and you say Kurvadibhyo ण्यः. प्रत्ययः समानः अस्ति. किमर्थं सूत्रद्वयं क्रियते इति चेत् अग्रे इत्युक्ते कुरुनादिभ्यो ण्यः इत्यत्र पाठितः ण्य प्रत्ययः तद्राजसंज्ञकः अस्ति. पूर्वं कुर्वादिभ्यो ण्यः इत्यत्र पाठितः ण्य प्रत्ययः तद्राजसंज्ञकः नास्ति. अतः तत्र बहुवचने भेदः जायते. So this difference is precisely picked up by Durghatavrittikara, and he says that in all such cases, Kauravyaha, Pashavaha and so on, let's consider that we are talking about general Kurus and not necessarily the specific ones whose kingdom is also called a Kuru. So tatra कुरुवादिभ्यो ण्यः इति सूत्रेण ण्य प्रत्ययः क्रियते चेत् तत्र बहुवचने कौरव्याः इत्येव भवेत्. So we can say that our context is that we don't want to talk about the Kuru specifically from the point of view of Janapada or Kshatriya and so on. Again, these are basically playing tricks. So one might have objections to this, परंतु कथंचित् स्थितस्य गतिः चिन्तनीया. अनेन न्यायेन अत्र सामान्यः कुरु शब्दः अस्ति इति चिन्तयित्वा कुर्वादिभ्यो ण्यः इति सूत्रेण यदि ण्य प्रत्ययः क्रियते तर्हि तत्र बहुवचने लुक् नैव सम्भवति. अतः तत्र कौरव्याः इति रूपम् अवश्यं भवति इति अग्रे तत्र स्पष्टीकृतं वर्तते. पश्यामः. So he says there is one sutram called kurvadibhyo ण्यः. तस्य सूत्रस्य कः अर्थः अस्ति इति चेत् अक्षत्रियवृत्ति कुरु शब्दात्. क्षत्रियवाचकः कुरु शब्दः नास्ति, because as soon as you say kshatriya there is janapada kshatriyad context comes over there. So tat vihaya अन्यः यः कुरु शब्दः अस्ति तत्र कुर्वादिभ्यो ण्यः. क्षत्रियवृत्तेः विषये तु कुरुनादिभ्यो ण्यः सः तद्राजसंज्ञकः तस्य लुक भवति. And he says that after doing the luk, the correct form is kuravaha, which is used in the literature. So this is not like a hypothetical thing. So he says bharavihi चिराय तस्मिन् कुरवश्चकासति. So कुरवः इति शब्दः तत्र भारविना प्रयुक्तः अस्ति. So saying that कौरव्यः कौरव्यौ कुरवः is not a hypothetical thing. एतादृशाः प्रयोगाः दृश्यन्ते. कुत्रचित् केनचित् कविना अशुद्धः प्रयोगः कृतः अस्ति तस्य कथञ्चित् स्पष्टीकरणं दातव्यम् इति आशयः. So this is not like every kavi is doing all these things. Kutrachit kenachit kriyate tasya spashtīkaranam asmabhihi datavyam.
तर्हि किमुच्यते? कुर्वादिभ्योऽण्यः इत्यत्रापि क्षत्रियगोत्रग्रहण अनुवृत्तेः सोऽपि क्षत्रियगोत्रवचनादेव. So he says kurvadibhyonyaha 41151 इत्यत्र पूर्वस्मात् कस्माच्चित् सूत्रात् क्षत्रिय गोत्र इति शब्दस्य कथंचित् अनुवृत्तिः भवति. एतादृशी अनुवृत्तिः क्रियते चेत् पूर्वादिभ्योऽण्यः इत्यत्र विद्यमानः ण्य प्रत्ययः अपि क्षत्रियाद् भवितुम् अर्हति. अतः अत्र कौरव्य इति शब्दः पूर्वादिभ्योऽण्यः इत्यनेन दीयमानस्य ण्य प्रत्ययस्य आधारेण सिद्ध्यति इति चिन्तयित्वा तस्य अतद्राजत्वात् लुक् न भवति इति वक्तव्यम् इति भागवृत्तिः. Bhagavrutti was a very well respected commentary on Ashtadhyayi which is not available today, unfortunately. Kashikayaha Anantaram, after Kashika there was yet another commentary like Kashika which is called Bhagavrutti. So this explanation has been given in Bhagavrutti which Durghata Vrittikara is also replicating over here. So Kurvadibhyonyaha इत्यत्रापि क्षत्रिय गोत्र ग्रहण अनुवृत्तेः सः अपि क्षत्रिय गोत्र वचनाद् इत्युक्ते अस्मिन् सन्दर्भे अपि भवति. सः तु तद्राजसंज्ञकः नास्ति, अतः तस्य लुक् नैव भवति. अनेन प्रकारेण कौरव्याः इति शब्दः सिद्ध्यति. So this is actually a very good explanation. I mean, in Siddhanta Kaumudi and Tattvabodhini, they have resorted to a different kind of explanation by adding yata pratyaya. They did not talk about this particular explanation, but this seems a very logical, and Kashika also talks about this explanation. So kurvadibhyo ण्यः iti sutrena, ण्यः iti bhavet. Kurvadibhyo ण्यः iti sutrena, kuru iti shabdat कश्चन भिन्नः ण्य इति प्रत्ययः विधीयते. सः तद्राजसंज्ञकः नास्ति, तस्य बहुवचने लोपः न भवति, सः प्रत्ययः अत्र प्रयोक्तव्यः. So in kurvadibhyo ण्यः sutram, Kashikakara also says the same thing. He first derives the word kauravya by kurvadibhyo ण्यः. Then he says कुरुनादिभ्योऽण्यः इति कुरु शब्दात् अपरः ण्य प्रत्ययः भविष्यति. A different ण्य प्रत्यय, सः तद्राजसंज्ञकः, that is तद्राजसंज्ञक, तस्य बहुषु लुका भवितव्यम्. बहुवचनस्य विषये तस्य तद्राज प्रत्ययस्य लुक् भवेत्. अयं तु श्रूयते एव. He clearly says this pratyaya will be heard, so you will get the form kauravyaha. The other pratyaya will not be heard, so there you will get the form kuravaha. Anena prakarena atra. See, the only questionable thing that we are doing over here is that if the context is of the Kauravas, the Janapada Kshatriya context is there, and still we are applying Kurvadibhyo ण्यः. That's the only missing, or that's the only weak link over here. परंतु तस्य कथंचित् स्पष्टीकरणं क्रियते. पूर्वादिभ्यो ण्यः इत्यत्र क्षत्रिय गोत्र ग्रहणस्य अनुवृत्तिं कृत्वा सः अपि क्षत्रियात् भवितुम् अर्हति. कुरुनादिभ्यो ण्यः इति अपि क्षत्रियादेव भवितुम् अर्हति इति कथंचित् तस्य समाधानं दीयते. The other example is also quoted over here. Tasyameva raghoho pandyaha. So pandyaha iti api atra udaharanam dattam asti. Tatra tu kaumudyam yat spashtikaranam diyate tadeva spashtikaranam atrapi dattam drishyate. Pandoho dyana vyaktavyaha iti dyana pratyay krute tasya tadrajatvat lukabhavyam iti prashne krute पांडौ साधवः पांड्याः इति कथंचित् तत्र साधुः इति यत् प्रत्ययः क्रियते. So again there is a small change over here. पांडौ साधवः इति उच्यते. So पांडु plus यत् इति कृतमस्ति. पूर्वम in the previous slide we saw पांड्ये साधवः. So that yat pratyaya is applied to Pandya, whereas Durghata Vrittikara applies the yata pratyaya to Pandu, which means he just says don't use the dhyana pratyaya at all.
पाण्डु प्लस यत इति पाण्ड्य इति कथञ्चित् साधयितुं शक्यते। अतः अत्रापि तत्र साधु इति यत् प्रत्ययः अस्ति, प्रकृतिः तु काचित् भिन्ना वर्तते। अनेन प्रकारेण अत्र कौरव्य तथा च पाण्ड्य इत्येतयोः शब्दयोः विद्यमानः तद्राजसंज्ञकप्रत्ययः तत्र बहुवचने लुक् कथं भवति, अपि च लुकं विना साहित्ये ये प्रयोगाः दृश्यन्ते तेषां साधुत्वं कथं ज्ञापनीयम् इति सर्वे विषयाः चर्चिताः वर्तन्ते। अत्रैव भवतां पुस्तके विद्यमानः 33+200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 34+200तमः पाठः कडङ्करः नो चेत् कडङ्गरः लघुभेदः, देयर इज अ क हियर एंड देयर इज अ ग हियर, एतयोः शब्दयोः विषये किंचित् विवृणोति। तत्र सर्वप्रथमं व्हाट द हेल इज दिस, किं नाम कडङ्करः नो चेत् किं नाम कडङ्गरः। तत्र कडङ्कर इति शब्दस्य विषये पश्यामः। कडङ्कर इत्युक्ते ड्राइड स्टैक of grains. So when the grains are removed, whatever stem, dried stem remains, we can also call it straw or hay, fodder. It becomes the food for the cows, bull and so on. So dhenave diyamanam khadyam, the stem or the remains when the grains are taken out, tasya kadankar iti samskrute nama asti. Panini has used this word himself. पाणिनिना स्वयं अपि कडङ्कर दक्षिणा छ इत्यस्मिन् सूत्रे कडङ्कर इति शब्दः प्रयुक्तः अस्ति। अस्य सूत्रस्य अर्थः नापेक्षते, केवलम् अस्मिन् सूत्रे कडङ्कर इति शब्दः अस्ति इति अस्माभिः ज्ञेयम्। तर्हि कडङ्कर इति शब्दस्य सिद्धिः कथम् इति चेत्, कडम् इत्युक्ते एडिबल, भक्षणीयम्, tat दूरीकरोति. So what is the edible part? It is the grains that have been removed. Atah kadam दूरीकरोति atmanah, from themselves they remove the grains, essentially the stack of the tree or the plant from which the grains are removed. So kadam ityukte bhakshaniyam दूरीकरोति, अस्मिन् अर्थे क्रू इत्यस्मात् धातोः खच इति प्रत्ययः भवति, निपात्यते, देयर इज नो सूत्रम, निपात्यते। सो क्रू इति धातोः खच इति प्रत्ययः निपात्यते, कड प्लस क्रू प्लस खच इति स्थिते अरुर्द्विषदजन्तस्य मुम इति सूत्रेण मुमागमे कृते, खच प्रत्ययस्य विषये नित्यं मुमागमः भवति, मुमागमे कृते कडङ्कर इति शब्दः सिद्ध्यति। सो कड प्लस क्रू प्लस खच, दिस इज द सीक्वेंस, कड प्लस क्रू प्लस खच। तत्र क्रू इत्यस्य कर इति परिवर्तनं, मध्ये म इति आगच्छति, कडङ्कर इति शब्दः सिद्ध्यति। सिद्धान्तकौमुद्यां तत्र तत्त्वबोधिन्याम् अपि अयं विषयः स्पष्टीकृतः अस्ति। कडङ्करोति इति विग्रहे निपातनात् खच, सो निपातनात् खच इति प्रत्ययः क्रियते, कडङ्कर इति शब्दः सिद्ध्यति। तत्र कड प्लस क्रू प्लस खच इति प्रक्रिया वर्तते। Then in this context, Tattvabodhini explains something interesting. Tattvabodhinikara says, कडङ्कर इति शब्दस्य स्थाने कुत्रचित् कडङ्गर इति गकारयुक्तः पाठः श्रूयते। अतः तत्त्वबोधिन्यां कडङ्गर इति शब्दस्य निर्देशः कृतः दृश्यते। तादृशः पाठः
उपेक्षः, इट इज इनकरेक्ट इति तत्वबोधिनी कारेण उक्तमस्ति। सः किं वदति, अत्र सिद्धान्तकौमुद्यामपि कडं करोति इति दत्तमस्ति, तत्र अमरकोशे अपि कडङ्करः इति शब्दः दृश्यते, अतः अमरकोशे अपि कडङ्करो बुसं क्लीबं, सिद्धान्तकौमुद्यामपि कडङ्करोति। अनेन प्रकारेण कडङ्कर इत्येव साधुशब्दः कडङ्गर इति गकारघटितः पाठः अशुद्धः अस्ति, कडङ्कर इति ककारघटितः पाठः एव उचितः, सः अमरकोशे अपि लभ्यते इति तत्र तत्वबोधिन्यां स्पष्टीकृतम् अस्ति। Having said that, we should not believe Tattvabodhini. Let's go open Amarakosha and see what Amarakosha says. And to our surprise, Amarakosha actually says Kadangaro busam klibe. So all the available editions of Amarakosha today give this word with a gakara over there, Kadangaro busam klibe. अपि च तत्र सुधा व्याख्याने कडङ्गर इत्येव शब्दस्य व्युत्पत्तिः अपि दत्ता अस्ति। So Sudha Vyakhyana says that originally Panini Sutram itself has Kadangara and not Kadankara. So essentially atra Vaiyakaranam Pakshadvayam asti. One group of people certify for Kadankara, second group of people, which include this Amarakosha and the Sudha Vyakhya, they certify for Kadangara. The ironical thing is, अमरकोशे कडङ्गर इति शब्दः अस्ति, परन्तु तत्वबोधिनी कारेण अमरकोशस्यैव उदाहरणं स्वीकृत्य तत्र कडङ्कर इति अस्ति इति उच्यते। प्रायेण तत्वबोधिनी कारस्य सकाशे अमरकोशस्य या कॉपी यत् पुस्तकम् आसीत् तत्र मुद्रणदोषः स्यात्, नो चेत् तत्र मैन्युअल राइटिंग मध्ये कश्चन दोषः जातः इति चिन्तयामः। परन्तु इदानीम् अत्र पक्षद्वयं दृश्यते, and both the parties say that the Panini Sutra is according to them. So idanim Moola Panini Sutram Kidrusham iti vaktum ne shakyate. The Sutra Patha has been transferred by the verbal tradition. It's very possible, very likely for K to get changed to G or G to get changed to K. Many of us also might make mistakes when we recite these. So tatra मूलरूपेण कड़ङ्करः इति शब्दः अस्ति उत मूलरूपेण कड़ङ्गरः इति शब्दः अस्ति इत्यस्मिन् विषये इदानीं किमपि वक्तुं न शक्यते, परन्तु कडङ्गर इति शब्दः तत्र अमरकोशस्य व्याख्याने दृश्यते। तत्र कडङ्गर इति शब्दस्य वृत्तिः व्युत्पत्तिः अपि दत्ता अस्ति। सो कथञ्चित् दे हैव टू जस्टिफाई। सो कडङ्गर इत्यत्र मूलरूपेण गृ धातोः अच् प्रत्यये कृते गर, तदनन्तरं च कडस्य गरः, कड इत्युक्ते भक्षणीयं, फॉर एग्जाम्पल फल, गरः इत्युक्ते गिरति, निगरणे शब्दे इति अर्थः अस्ति, परन्तु आत्मनः सकाशात् दूरीकरोति इति अर्थः अत्र स्वीक्रियते। सो ऑल दिस इज काइंड ऑफ अ सर्कस। धातूनाम् अनेकार्थत्वात् शब्दे इति यद्यपि मूलः अर्थः अस्ति, तथापि सकाशात् गिरति इत्युक्ते शब्दं कृत्वा दूरीकरोति इति कथञ्चित् अर्थः स्वीक्रियते। अतः कडम् आत्मनः सकाशात् गिरति इत्यस्मिन् अर्थे कडङ्गरः इति शब्दः जायते। सो धातु इज डिफरेंट। अर्लियर इट वाज कृ, नाउ इट इज गृ, the one that separates out the human edible things like grains and fruits from oneself, that is the stack of that particular plant, that is kadangara iti eka prakareण व्युत्पत्तिः दीयते। सो गृ शब्दे नो चेत् गृ निगरणे इत्यस्मात् अच् प्रत्यये कृते गरः इति शब्दः, कडस्य गरः कडङ्गरः, कडङ्गर इति पाणिनि निर्देशात् मुक मुगागमः भवति इति तेन अत्र उक्तमस्ति। यद्वा और अनदर व्युत्पत्तिः अस्ति, कडति इत्यस्मात् धातोः क्विप् प्रत्ययः क्रियते। सो कड इत्यस्मात् धातोः क्विप् प्रत्यये कृते कड डकारान्तः शब्दः। सो दिस अर्लियर वाज अकारान्त वर्ड कड,
Now this is dakarant kada iti shabdah, husk, the cover of the grain, ityasmin arthe prayujyate. Kad cha tad angam cha. So kada and whatever is inside it, the grains. So kad cha tad angam cha kadangam. Kadangam is essentially the complete grain, including the cover and the inner part. Tat rati ityukte dadati. So kadanga dadati. So basically gives the grains for human beings and gives the husk for animals. So kadangam rati इत्यस्मिन् अर्थे कडंग इति उपपदस्य उपस्थितौ रा इति धातुः क इति प्रत्ययः कडंगर इति शब्दः कथंचित् सिद्ध्यति. The one that gives the husks and the grains is kadangara. So अत्र प्रथमं यत् विवरणं तत्र गृ इति धातुः, द्वितीयं यद् विवरणं तत्र रा इति धातुः. अनेन प्रकारेण अत्र व्याख्याने अपि उक्तमस्ति कडति इति क्विप, कड च तदंगम च कडंगम राति इत्युक्ते रादाने ददाति आतोनुपसर्गे कः इति सूत्रेण क प्रत्ययः. इति सर्वम् उक्त्वा he acknowledges the पाठभेद. He says हरदत्त पाठे कडंकर इति यः शब्दः दृश्यते तत्र तु कृ इति धातुः अस्ति. अतः अत्र सुधा व्याख्याने उभयथा प्रामाण्यं नो चेत् उभयथा भेदः स्वीकृतः अस्ति. मूलरूपेण कडंगरः इति शब्दः, परन्तु पाठभेदेन कुत्रचित् कडंकरः इति शब्दः उभयः भवितुम् अर्हति. तत्र मल्लिनाथेन रघुवंशस्य व्याख्याने, सो इन रघुवंश आल्सो कडंगर इति गकार घटितः शब्दः श्रूयते. सो कडंगर इति शब्दस्य अमरकोश प्रामाण्यं तत्र रघुवंशे मल्लिनाथेन संजीवनी व्याख्याने दत्तमस्ति. कडंगरो बुसं क्लीबे धान्यत्वचितुषः पुमान् इति अमरः इति सः वदति. शब्दकल्पद्रुमे अपि कडंगर इति शब्दः दृश्यते. तत्र गिरतेः धातोः कर्मणि खच नो चेत् गुरु धातोः अच इति प्रत्यये कृते कडंगरः इति शब्दः साधितः वर्तते. अतः कडंकर तथा कडंगर उभयथा साधुत्वम् अस्ति. कैश्चन पंडितैः कडंकर इति स्वीक्रियते, कैश्चन पंडितैः कडंगर इति स्वीक्रियते. द्वयोः अपि साधुत्वं स्वीकर्तव्यम् इति अत्र आशयः. अत्रैव भवतां पुस्तके विद्यमानः 34,200तमः पाठः समाप्तः.